ॐ नमो बुद्धाय। ॐ नमो धर्माय। ॐ नमो संघाय। अद्वय परमार्थ आर्यमञ्जुश्री नाम संगीतिः। अध्येशना। ॐ नमः श्रीमहामञ्जुनाथाय। अथ वज्रधर श्रीमान् दुर्दान्तदमकपरः त्रिलोकविजयवीरो कुहिराट् कुलिशेश्वरः विबुद्धपुण्डरीकाक्षः प्रोत्फुल्लकमलाननः प्रोल्लालयन् वज्रवरं स्वाकरेण मुहुर्मुहुः भ्रुकुटितरङ्गप्रमुखैर्नन्दिर्वज्रपाणिभिः दुर्दान्तदमकैर्वीरैर्वीरविभत्सरूपिभिः उल्लालयद्भिः स्वाकरैर्प्रस्फुटवज्रकोटिभिः प्रज्ञोपायमहाकरुणा जगदर्थकरैर्परैर्हृष्टतुष्टशयैर्मुद्दितैः क्रोधविग्रहरूपिभिः बुद्धकृत्याकरैर्नाथैः सार्धं प्रणतविग्रहैः प्रणम्यनाथं सम्बुद्धं भगवन्तं तथागतं कृताञ्जलिपुटो भूत्वा इदमहास्थितोग्रता मद्दित्ताय ममर्थाय अनुकम्पाय मे विभो मायाजालविसम्बोधिर्यथालाभिभवं ह्यहम् अज्ञानपङ्कमगनानं क्लेशव्याकुलचेतसं हिताय सर्वसद्वानम् अनुत्तारफलब्धये प्रकाशयतु सम्बुद्धो भगवन् शास्त्रजगद्गुरु महासमयतत्त्वज्ञ इन्द्रियाशयवित्परः भगवन् ज्ञानकायस्य महोस्नीसस्य गिस्पतेः मञ्जुश्रीज्ञानसत्त्वस्य ज्ञानमूर्ते स्वयंभुवः गम्भीरार्थमुदारार्थं महार्थामं समं शिवम् अद्दिमद्यानकल्याणीं नाम संगीतिमुत्तमम् यतीतिर्भासितबोधैर्भासिष्यन्ते ह्यनागतः प्रत्युत्पन्नश्च सम्बुद्धा यं भासन्ते पुनः पुनः मायाजाले महातन्त्रे याचस्मिन् सम्प्रगीयते महावज्रधरैरिष्टैर्मेयैर्मन्त्रधारिभिः अहं चैनं धरं यिष्यं यानिर्यानद्रयशयः यथावहं यः नाथ सर्वसम्बुद्धगृहदृक् प्रकाशयिष्य सत्त्वानं यथाशयविश्यसतः अशेषक्लेशनाशाय अशेषज्ञानहानये एवमध्येयगुहेन्द्रो वज्रपाणिस्तथागतं कृताञ्जलिपुटो भूत्वा प्रवाकाय स्थितोग्रता इति अध्येशनज्ञानगाथा षोडशा। अथ शाक्यमुनिर्भगवन् सम्बुद्धद्विपदोत्तमः निर्नम्यायतं स्फीतं स्वाजिह्वं स्वमुखच्छुभम् स्मितं सन्दर्शय लोकानम् अप्पायत्रयशोधनं त्रिलोकभासकरणं चतुर्मारारिशासनं त्रिलोकमापूरयन्त्या भ्रम्या मधुरया गिरा प्रत्याभासदगुहेन्द्रं वज्रपाणिं महाबलं साधु वज्रधर श्रीमान् साधु ते वज्रपाणये यस्तं जगदितार्थय महाकरुणान्वितः महारथं नाम संगीतिं पवित्रमगनाशिनीं
मञ्जूश्रीज्ञानकायस्य मत्ता श्रोतुं समुद्यतः ततसाधुदेशयं येष अहं ते गुह्यकादिपः शृणु त्वामेकगमनस्ततसाधु भगवन्निति। इति प्रतिवचनज्ञानगाथा 6। अथ शाक्यमुनिर्भगवन् संकलं मन्त्रकुलं महत् मन्त्रविद्याधरकुलं व्यावलोक्याकुलं त्रयं लोकलोकोत्तरकुलं लोकालोकाकुलं महत् महामुद्रकुलं त्रयं महुस्नीस्यस्कुलं महत्। इति षट्कुलावलोकनज्ञानगाथे 2। इमं सन्मन्त्रराजानं संयुक्तमद्वयोदयम् अनुत्पादर्मिणीगाथं भासते स्म गिरं पतेः। अ आ इ ई उ ऊ ए ऐ ओ औ अं अः स्थितो हृदि ज्ञानमूर्तिरहं बुद्धो बुद्धानं त्राद्वर्तिनम्। ॐ वज्रतिक्तदुःखचेत प्रज्ञाज्ञानमूर्तये ज्ञानाकायावकीश्वर प्रपचनायते नमः। इति मायाजालाभिसम्बोधे क्रमगाथस्तिस्रः। तद्याथ भगवन् बुद्धः सम्बुद्धकारसम्भवः आकारसर्ववर्णज्ञो महर्ता परमाचरः महाप्राणो यनुदपादो वागोदहारवर्जितः सर्वभीलापहेद्वाक्य सर्ववक्षुप्रवस्वरः महाराग सर्वसत्त्वारतिङ्करः महाद्वेष सर्वक्लेश महारिपुः महामोहो मूढिर्मोहसूदनः महाक्रोधो महाक्रोधरिपुर्महान् महालोभ सर्वलोभनिषूदनः महाकामो महाशोक्यो महामोदो महारतिः महारूपो महाकायो महावर्णो महावपुः महानाम महोदारो महाविपुलमण्डलः महाप्रज्ञो युधधरो महाक्लेशं कुशोग्रणिः महायश महाकृतिर्महाज्योतिर्महाद्युतिः महामायाधरो विद्वान् महामायर्थसाधकः महामायारतिरतो महामायेन्द्रजालिगः महादानपतिश्रेष्ठो महाशीलाधरो गृणिः महाछन्तिधरुधिरो महावीर्यपराक्रमः महाध्यानसमाधिस्थो महाप्रज्ञशरीरधृक् महाबलो महोपायः प्राणिधृज्ञानसागरः महामैत्रीमयो मेयो महाकरुणिकोग्रदिः महाप्रज्ञो महाधीमान् महोपायो महाकृतिः महारिद्धिबलोपेतो महावेगो महाजवः महारिद्धिको महेशाख्यो महाबलापरक्रमः महाभावदृसम्भेत महावज्रधरो गणः महाक्रूरो महारौद्रो महाभयभयङ्करः महाविद्योतमो नाथो महामन्त्रोतमो गुरुः महायानानयारूढो महायानानयोतमः। इति वज्रधातुमण्डलयानगाथश्चतुर्दश। महावैरोचनो बुद्धो महामौनी महामुनिः महामन्त्रयनुद्बुद्धो महामन्त्रनयात्मकः दशपारमितौ प्राप्तो दशपारमिताश्रयः दशपारमितशुद्धिर्दशपारमितनयः दशभूमीश्वरो नाथो
दश भूमि प्रतिष्ठितः दश ज्ञानविशुद्धात्मा दश ज्ञानविशुद्धधृक् दशाकारो दशार्थार्थो मुनीन्द्रो दशबलो विभुः अशेषविश्वार्थकारो दशकारवशी महान् अनादिर्निष्ठप्रपञ्चात्मा शुद्धात्मा तथात्मकः भूतवादी यथावादी तथाकारी अनन्यवक् अद्वयोद्वयवादी च भूतकोटिव्यवस्थितः नैरत्न्यसिंहनिर्नादी कुतीर्त्यमूर्गभीकरः सर्वत्र गोमोधागतस्तथा गता मनोजवः जिनोजितारिविर्जयी चक्रवर्ती महाबलः गणमुख्यो गणाचार्यो गणेशो गणपतिर्वशी महानुभावो वैरेग्यो नाननेयो महानयः वागीशो वक्पतिर्वग्मी वाचस्पतिरनन्तगी सत्यवत् सत्यवादी च चतुसत्योपदेशकः अवेवर्तिको ह्यनागामी खड्गप्रत्येकनायकः नाननिर्णयनिर्यातो महाभूतेककारणः अर्हञ्चिनश्रवो भिक्षुर्वीतरागो जितेन्द्रियः क्षेमप्राप्तो भयाप्राप्तः शीतीभूतो ह्यनाविलः विद्याचरणसम्पन्नः सुगतो लोकवित्परः निर्मामुनिरहङ्कारः सत्यद्वयान स्थितः संसारपारकोटिस्थः हृदकृत्य स्थलस्थितः कैवल्यज्ञाननिष्ठुता प्रज्ञाशस्तो विदारणः सन्धर्मधर्मरट्वस्वला लोकालोककरपरः धर्मेश्वरो धर्मराजा श्रेयो मार्गोपदेशकः सिद्धार्थसिद्धसङ्कल्प सर्वसङ्कल्पवर्जितः निर्विकल्पो क्षयो धातुर्धर्मधातुर्परो व्यवः पुण्यवन् पुण्यसम्भारो ज्ञानं ज्ञानकरमहत् ज्ञानवन् सदसज्ज्ञानी संधारद्वायसंवृतः शश्वतो विश्वरयोगी ध्यानं देयो धियं पतिः प्रत्यत्मवेद्ययाचलः परमाद्यस्त्रिकायधृक् पञ्चकायात्मको बुद्धः पञ्चज्ञानात्मको विभुः पञ्चबुद्धात्ममुकुटः पञ्चचक्षुरसङ्घधृक् जनकसर्वबुद्धानां बुद्धपुत्रः परोवरः प्रज्ञाभावोद्भवो योनिर्धर्मयोनिर्भवन्तकृत् कनेकसारो वज्रात्मा सद्यो जातो जगत्पतिः गगनोद्भावस्वयंभू प्रज्ञाज्ञाननलो महान् वैरोचनो महादीप्तिर्ज्ञानज्योतिर्विरोचनः जगत्प्रदीपो ज्ञाननको महातेजप्रभस्वरः विद्याराजो ब्रह्मन्त्रेषु मन्त्रराजो महारथकृत् महुस्निशोद्भुतोऽस्निशो विश्वदर्शी वियप्पतिः सर्वबुद्धात्मभावज्ञो जगदानन्दलोचनः विश्वरूपी विधात च पूज्यो मन्यो महाऋषिः कुलत्रयाधरो मन्त्री महासमयमन्त्रधृक् रत्नत्रयाधरो श्रेष्ठस्त्रियानोत्तमदेशकः अमेघपाशो विजयी वज्रपाशो महाग्रहः वज्रङ्कुशो महापाशः इति सुविशुद्धधर्मधातुज्ञानगाथः पदो न पञ्चविंशतिः वज्रभैरवभीकरः क्रोधरट्षण्मुखो भीमः षण्नेत्रषड्भुजो बलिः द्रष्टकारलकङ्कालो हलाहलशताननः
यमन्तको विघ्नराजो वज्रवेगो भयङ्करः विद्युष्टवज्रहृद्वज्रो मायावज्रो महोदरः कुलीशेषु वज्रयोनिर्वज्रमण्डो नभोपमः अचलेकजटाटोपो गजाचर्मपटार्द्रध्री हाहाकारो महाघोरो हीहीकारो भयानकः अट्टहासो महाहासो वज्रहासो महारवः वज्रसत्त्वो महासत्त्वो वज्रराजो महासुखः वज्रचण्डो महामोदो वज्रहुङ्कारहुङ्कृतिः वज्रवाणायुधधरो वज्रखड्गो नकृन्तनः विश्ववज्रधरो वज्री एकवज्रीरनञ्जः वज्रज्वालाकरालाचो वज्रज्वालाशिरोरुहा वज्रवेषो महावेश शताचो वज्रलोचनः वज्ररोमङ्कुरानातुर्वज्ररोमेकविग्रह वज्रकोटिनखारम्भो वज्रसाराघनच्छवी वज्रमलाधर श्रीमान् वज्रभारनभूषितः हट्टहासो निर्घोषो वज्रघोषो षडाक्षरः मञ्जुघोषो महानादस्त्रैलोक्यकारवो महान् आकाशधातुपर्यन्त घोषो घोषावतांवरः इत्यादर्शज्ञानगाथः पदेन सार्धं 10 तदाथभूतरेणात्म्य भूतकोटिरनक्षरः शून्यतावादिपुरुषभ्यो गम्भीरोदारगर्जनः धर्मशङ्खो महाशब्दो धर्मघण्टी महारणः अप्रतिष्ठितनिर्वाणो दशाधिकधर्मदुन्दुभिः अरूपरूपवानग्र्यो नानारूपो मनोमयः सर्वरूपावभासशिराशिष प्रतिबिम्बद्री अप्रदुष्यो महेशाख्यस्त्रेधातुकमहेश्वरः समुच्चेतर्यमार्गस्थो धर्मकेतुर्महोदयः त्रैलोक्यकाकुमारङ्गः स्थाविरोभृत्प्रजापति द्वात्रिंशल्लक्षणाधार कन्तस्त्रैलोक्यसुन्दरः लोकज्ञानगुणाचार्यो लोकाचार्यो विशस्दः नतस्त्रता त्रिलोकप्ता शरणं त्ययानुत्तरः गगनभोगसम्भोग सर्वज्ञानसागरः अविदण्डकुशसम्भेद भावपञ्जारधारणः शमितशेषसङ्क्लेश संसारर्णवपारगः ज्ञानाविशेषमुकुटः सम्यक् सम्भूतभूषणः त्रिदुःखदुःखकशमनस्त्रन्तेऽनन्तस्त्रिमुक्तिगः सर्ववारणनिर्मुक्ता आकाशसमतङ्गतः सर्वक्लेशमलातीतस्त्राद्वानाद्वागतिं गतः सर्वसत्त्वा महानागो गुणशेखरशेखरः सर्वोपधिविनिर्मुक्तो व्योमवर्त्मनिषु स्थितः महाचिन्तामणिधारः सर्वरत्नोत्तमो विभुः महाकल्पतरुस्फीतो महाभद्रघटोत्तमः सर्वसत्त्वार्थकृत्कार्त हितैषी सत्त्ववत्सलः शुभाशुभज्ञकालज्ञ समयज्ञ समयी विभुः सत्त्वेन्द्रियज्ञो वेलज्ञो विमुक्तिदायकोविदः गुणिगुणज्ञो धर्मज्ञ प्रशस्तो मङ्गलोदयः सर्वमङ्गलमङ्गल्य कीर्तिर्लक्ष्मीर्यशः शुभः महोदसावो महोश्वासो महानन्दो महारतिः सत्कारसत्कृतिर्भूति
प्रमोदाश्रेयशस्पतिः वैरिण्यो वरदश्रेष्ठः शरण्यशरणोत्तमः महाभयारिप्रवरो निशेषभयनाशनः शिखी शिखण्डी जटिलो जटिमोण्डी किरीटिमान् पञ्चान पञ्चशिखः पञ्चचीरकशिखरः महाव्रताधरो मौञ्जी ब्रह्मचारी व्रतोत्तमः महातपस्तपोनिधस्स्नातको गौतमोऽग्रणिः ब्रह्मविद् ब्रह्मणो ब्रह्मा ब्रह्मनिर्वाणमाप्तवान् मुक्तिर्मोक्षो विमोक्षङ्गो विमुक्तिसन्तता शिवः निर्वाणनिर्वृत्तिशान्ति श्रेयो निर्यानमन्तकः सुखदुःखन्तकृनिष्ठा वैराग्यमुपाधिक्षयः अजयुनुपामो व्याक्तो निरभासो निरञ्जनः निष्कालसर्वगो व्यापी सूक्ष्मो बीजमानस्रवः अरजो विरजो विमलो वन्तदेशो निरामयः सुप्रबुद्धो विबुद्धात्मा सर्वज्ञः सर्ववित्परः विज्ञानधर्मतातीतो ज्ञानमद्वायरूपधृक् निर्विकल्पो निराभागस्त्राद्वासम्बुद्धकार्यकृत् अनादिनिधनो बुद्धा आदिबुद्धो निरन्वयः ज्ञानेकचक्षुरमलो ज्ञानमूर्तिस्तथागतः वागीश्वरो महावादी वादिरट्वधिपुङ्गवा वादातं वारो वीरिष्ठो वादिसिंहो पराजितः समन्तदर्शी प्रमोदस्तेजोमलिसुदर्शनः श्रीवत्ससुप्रभो दीप्तिर्भावासुराकराद्युतिः महाभिषग्वरश्रेष्ठः शल्याहार्ता निरुत्तरः अशेषभेषजतरु लेशव्याधिमा हरिभुः त्रैलोक्यतिलकाकन्ता श्रीमन्नक्षत्रमण्डलः दशाधिव्योमपर्यन्तो धर्मध्वजा महोत्सयः जगच्छत्रैकविपुलो मन्त्री करुणमण्डलः पद्मनोत्रेश्वर श्रीमन् रत्नच्छत्रो महाविभुः सर्वबुद्धमहाराजः सर्वबुद्धात्मभावधृक् सर्वबुद्धमहायोगः सर्वबौद्धैकशासनः वज्ररत्नाभिषेकश्री सर्वरत्नाधिपेश्वरः सर्वलोकेश्वरपति सर्ववज्रधराधिपः सर्वबुद्धमहाचित्त सर्वबुद्धमनोगतिः सर्वबुद्धमहाकाय सर्वबुद्धसरस्वतिः वज्रसूर्यमहालोको वज्रेन्दुविमलाप्रभः वीरागदिमहारागो विश्ववर्णोज्ज्वलाप्रभः सम्बुद्धवज्रपर्यङ्को बुद्धसङ्गीतधर्मधृक् बुद्धपद्मोदभाव श्रीमान् सर्वज्ञानकोशधृक् विश्वमायाधरो राजा बुद्धविद्याधरो महान् वज्रतीक्ष्णो महाखड्गो विशुद्धपरमाचरः दुःखच्छेदमहायानो वज्रधर्मा महायुधः जिनाजिग्वज्रगम्भीर्यो वज्रबुद्धार्यथार्थवित् सर्वापारमितपूरी सर्वभूमिविभूषणः विशुद्धधर्मनेरात्म्य सम्यग्ज्ञानेन्दुहृत्प्रभः मायाजालमहोद्योग सर्वतन्त्राधिपरः अशेषवज्रपर्यङ्को निशेषजानकायधृक् समन्तभद्रसुमती क्षितिगर्भो जगद्धृती सर्वबुद्धमहागर्भो विश्वनिर्माणचक्रधृक् सर्वभावस्वभावज्ञ सर्वभावस्वभावधृक्
अनुत्पादधर्मविश्वार्थ सर्वधर्मस्वभावदृक् एकछन्महाप्रज्ञ सर्वधर्मावबोधदृक् सर्वधर्माभिसमयो भूतान्तमुनिरग्रदिः स्मितसुप्रसन्नात्मा सम्यक् सम्बुद्धबोधृदिक् प्रत्यक्ष सर्वबुद्धानं ज्ञानर्चि सुप्रभस्वरः इति प्रत्यवेशनज्ञानगाथाद्वयचत्वरिंशत् इष्टार्थसाधकपार सर्वपायविशोधकः सर्वसत्त्वोत्तमो नाथ सर्वसत्त्वप्रमोचकः क्लेशसङ्ग्रामशूरेक अज्ञानरिपुदर्पः दिशृङ्गारधार श्रीमान् वीरविवत्सरूपधृक् बहुदण्डशताक्षेप पदानि चेपनर्तनः श्रीमच्छतभुजाभोग गगनाभोगनर्तनः एकपदातलक्रन्त महीमण्डतले स्थित ब्रह्माण्डशिखरक्रन्त पादङ्गुष्ठानखे स्थित एकार्थोद्वयधर्मार्थ परमार्थो विनश्वरः ज्ञानविज्ञप्तरूपार्थश्चित्तविज्ञानसन्ततिः अशेषभावरथरति शून्यतारतिर्गतिः भावरागाध्यतीतश्च भावत्रयमहारतिः शुद्धशुभ्रभ्रधावलः शरच्चन्द्रं शुशुभ्रवः बालर्कमण्डलच्छय्यो महारागनखप्रभः इन्द्रनीलाग्रसच्चिरो महानीलाकचग्रदिक् महामणिमयूखाशिर्बुद्धनिर्वाणभूषणः लोकधातुशताकम्पी रित्तिपादमहाक्रमः महस्मृतिधरस्तत्त्वश्चतुस्मृतिसमाधिरट् कोद्यङ्गकुसुमामोदस्तथागतगुणोदधी अष्टाङ्गमार्गनयावित् सम्यक् सम्भूतमार्गवित् सर्वसत्त्वमहासङ्गो निसङ्गो गगनोपमः सर्वसत्त्वमनोजातः सर्वसत्त्वमनोजवः सर्वसत्त्वेन्द्रियार्थज्ञ सर्वसत्त्वमनोहरः पञ्चस्कन्धरतत्त्वज्ञ पञ्चस्कन्धविशुद्धधृक् सर्वनिर्याणकोटिस्थ सर्वनिर्याणकोविदः सर्वनिर्याणमार्गस्थ सर्वनिर्याणदेशकः द्वादशङ्गो भवोद्घातो द्वादशाकारशूद्रदिक् चतुस्सत्यानयाकार अष्टज्ञानावबोधदृक् द्वादशाकारसत्यार्था षोडशाकारतत्त्ववित् विशद्यकारसम्बोधिर्विबुद्धसर्ववित्परः अमेयबुद्धनिर्माण कायकोटिविभावकः सर्वचनाभिसमयः सर्वचित्ताचनार्थवित् नानायाननयोपाय जगदर्थविभावकः यानर्त्रियाननिर्यात एकयानफले स्थिता क्लेशधातुविशुद्धात्मा कर्मधातुचयङ्करः ओगोधादिसमुत्तीर्णो योगकन्तारनिःश्रुतः क्लेशोपक्लेशसङ्क्लेश सुप्रहीनसवासनः प्रज्ञोपायमहाकरुणा अमोघजगदर्थकृत् सर्वसंज्ञाप्रहीनार्थो विज्ञानार्थो निरोधदृक् सर्वसत्त्वमनोविषया सर्वसत्त्वमनोगतिः सर्वसत्त्वमनुन्तस्थस्तच्चित्तसमतङ्गतः सर्वसत्त्वमनोहलादि सर्वसत्त्वमनोरतिः सिद्धान्तो विभ्रमभेद
सर्वभ्रान्तिविवर्जितः निसन्दिग्धमतिस्त्यार्थः सर्वार्थतिस्कृणात्मकः पञ्चस्कन्धर्तत्रिकालः सर्वचनविभावकः एकचनविसम्बुद्धः सर्वबुद्धस्वभावदृक् अनङ्गकायकायग्र कायकोटिविभावकः अशेषरूपसन्दर्शी रत्नकेतुर्महामणिः इति समतज्ञानगाथश्चतुर्विंशतिः सर्वसम्बुद्धबोधभ्यो बुद्धबोधेरनुत्तरः अनच्चारुमन्त्रयोनिर्महामन्त्रोकुलत्रयः सर्वमन्त्रार्थजनको महाबिन्दुरनाक्षरः पञ्चचारो महाशून्यो बिन्दुशून्यषडाक्षरः सर्वकारो निराकारः षोडशार्धाद्बिन्दुदिक् अकालकलानतीतश्चतुर्ध्यायानकूटदृक् सर्वध्यानकलाभिज्ञा समाधिकुलगोत्रवित् समाधिकायकायग्र सर्वसम्भोगकायरट् निर्माणकायकार्यज्ञो बुद्धनिर्माणवंशदृक् दशाधिकविश्वनिर्माणो यथावज्जगदर्थदृक् देवती देवो देवीन्द्रः सूरेन्द्रो दानवादिवः अमरेन्द्रशुरगुरुः प्रमथ प्रमथेश्वरः उत्तीर्णभावकन्तार एकशास्त्रजगद्गुरुः प्रख्यातदशदिक्लोको धर्मदानपतिर्महान् मैत्रीसन्नः सन्नद्धः करुणावर्मवर्मितः प्रज्ञाखड्गो धनुर्वान् क्लेशज्ञानरनञ्जः माररिर्मारजिद्वेरच् चतुर्मारभयन्तकृत् सर्वमारचमुजेता सम्बुद्धलोकनायकः वन्द्यापूज्योऽभिवाद्यश्च माननीयश्च नित्यशः अर्चनीयात्मको मान्यो नमस्य परमो गुरुः त्रैलोक्यकाक्रमगतिर्व्योमपर्यन्तविक्रमः त्रैविद्यश्रोत्रिया पुतः षडाविक्या षडानुस्मृति बोधिसत्त्वो महासत्त्वो लोकातीतो महार्दिकः प्रज्ञापारमितानिष्ठा प्रज्ञातत्त्वात्वमागतः आत्मवित्पारविद् सर्वो सर्वीयो याग्रपुद्गलः सर्वोपमामतिक्रन्तो ज्ञेयो ज्ञानाधिपरः धर्मदानपतिश्रेष्ठश्चतुर्मुद्रार्थदेशकः पर्युपस्यातमो जगतं निर्यनत्रययायिनम् परमार्थविशुद्धश्रीस्त्रैलोक्यसुभगो महान् सर्वसम्पत्करः श्रीमान् मञ्जुश्रीश्रीमतांवरः इति कृत्यनुष्ठानज्ञानगाथा पञ्चदश नमस्ते वरदवज्रज्ञा भूतकोटे नमस्तुते नमस्ते शून्यतागर्भ बुद्धबोधे नमस्तुते बुद्धरागा नमस्तेस्तु बुद्धकाम नमो नमः बुद्धप्रीते नमस्तुभ्यं बुद्धमोदा नमो नमः बुद्धस्मिता नमस्तुभ्यं बुद्धहास नमो नमः बुद्धवाच नमस्तुभ्यं बुद्धभाव नमो नमः अभावद्भाव नमस्तुभ्यं नमस्ते बुद्धसम्भवः गगनोद्भाव नमस्तुभ्यं नमस्ते ज्ञानसम्भवः मायाजाला नमस्तुभ्यं नमस्ते बुद्धनाटकः नमस्ते सर्वसर्वभ्यो ज्ञानकाय नमस्तुते इति पञ्चस्तथागतस्तुतिः ज्ञानगाथः पञ्च ॐ सर्वधर्मभाव स्वभाव विशुद्ध वज्र आ
अह प्रकृतिपरिशुद्धः सर्वधर्मः यदुत सर्वतथागतज्ञानकायस्य मञ्जूश्रीपरिशुद्धितामुपादयेति। अह सर्वतथागतहृदय हर हर ॐ ह्रीं भगवन् ज्ञानमूर्तिवगीश्वरा महावच्च सर्वधर्म गगनमलसुपरि शुद्धधर्मधातुज्ञान गर्भ अह इति मन्त्रविनायसः। अथ वज्रधर श्रीमान् हृष्टतुष्टकृताञ्जलिः प्रणम्य नाथं सम्बुद्धं भगवन्तं तथागतम्। अन्यश्च बहुभिन्नार्थैः गुहेन्द्रे वज्रपाणिभिः सार्धं क्रोधराजानैः प्रोवाचुच्चैरिदं वचः। अनुमोदमहे नाथ साधु साधु सुभाषितं कृतो युष्माकं महानार्थ सम्यक् सम्बोधिप्रापकः। जगतश्चप्यनाथस्य विमुक्तिफलकाङ्क्षिणः श्रेयो मार्गो विशुद्धोऽयं मायाजालनयोदितः। गम्भीरोदारवैपुल्यो माहरतो जगदर्थकृत् बुद्धानं भीषयो ह्येष सम्यक् सम्बुद्धभासितः इति उपसंहारगाथः 5। आर्यमायाजाला षोडश सहर्षिकन् महायोगतन्त्रन्तः पादिसमाधिजलापटलत् भगवता श्रीशाक्यमुनिना भासिता भगवते मञ्जूश्रीज्ञानसत्त्वस्य द्वाय परमार्थ नामसंगीति परिसमाप्तः। ये धर्म हेतुप्रभाव हेतुं तेषां तथागतो यावदत् तेषां स यो निरोध एवं वादी महाशमनः। ॐ नमो बुद्धाय। ॐ नमो धर्माय। ॐ नमो संघाय। भवतु सब्बमङ्गलम्।